रत्नैः कल्पितमासनं हिमजलैः स्नानञ्च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाती चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते ल्पितं गृह्यताम् सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्य साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा केतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाणप्रभो <laughs> आत्मा त्वं गिरिजामतिः सहचरा प्राणा गृहम् चना निद्रा समाधिस्थितिचारपदयोप्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं सिंहोतवाराधनम् <गण> करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमविहितं वा सर्वमेतक्षमस्व क्षमस्व जय जय करुणाब्धे श्रीमहादेवंभो इति श्रीमश्शङ्कराचार्यकृतम् श्रीशिवमानसपूजास्तोत्रं सम्पूर्णम्